अथ श्री शिव सहस्रनामम्। स्थिरः स्थाणुः प्रभुर्भीमः प्रवरो वर्दोवरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटिचर्मी शिखी खड्गी सर्वांगः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभु प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेश प्रच्छन्नः सर्वलोक प्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभी पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधि सहस्राक्षो विशालाक्षः सोमो नक्षत्र साधकः चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नघः महातपा घोरतपा अदीनो दीन साधकः संवत्सरकरो मंत्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेतः सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकंठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिः दिग्वासः काम एव च मंत्रवित् परमो मंत्रः सर्वभावकरो हरः कमण्डलूधरो धन्वी बाणहस्तः कपालवान् अशनीशतघ्नी खड्गी पट्टिशी चायुधी महान् स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णीशी च सुवकाश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः त्रिजटी चीरवासाश्च रुद्रः सेनापतिर्विभुः अहश्चरो नक्तञ्चरस्तिग्मन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्र चर्माम्बरावृतः कालयोगी महानादः सर्वकामश्चतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थोजितो वरः गंभीर घोषा गंभीरो गंभीरा बलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षपर्ण स्थितिर्विभुः सुतीक्ष्ण दशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो वडवामुखः हुताशन सहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजय कालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखीमुंडी जटिज्वाली मूर्तिजो मूर्धगो बली वेणवीपणमीताली खली कालकटंकटः नक्षत्र विग्रह मतिर् गुणबुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुशरणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महीचारी श्रुतस्तथा सर्वतूर्यनिनादी च सर्वातोद्य परिग्रह व्यालरूपो गुहावासी गुहोमाली तरंगवित् त्रिदशस्त्रिकाल धृक्कर्म सर्वबंध विमोचनः बंधनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः सांख्यप्रसादो दुर्वासः सर्वसाधु निषेवितः प्रस्कंदनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववासः सर्वचारी दुर्वासा वासवो अमरः हेमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकासप्रसादश्च सुबलो बलरूपधृत् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति यवशः खगः रौद्ररूपोंशुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरो अकरः मुनिरात्मनिरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यश्वत्थोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च
विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्तावृत्तकरस्थालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रम पूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावः बीजाध्यक्षो बीजकर्ता अव्यात्मा अनुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवच्छक्र एव च नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निर्ज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृष्णः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रः स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघु उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्ठश्च महाहनुः महानासो महाकम्बुर् महाग्रीवः श्मशानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधि महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुः अनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य ऋक्सहस्रामितेक्षणः यजुःपादभुजो गुह्य प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो यम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्ल आयुश्चैविपरोपरः गन्धर्वो ह्यदितिस्ताक्ष्र्य सुविज्ञेय सुशारदः परश्वधायुधो देव अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलोनलः बन्धनो बन्धकर्ता च सुबन्धन विमोचनः स यज्ञारिः स कामारिः महादंष्ट्रो महायुधः बहुधा निन्दितः शर्वः शङ्करः शङ्करो अनघः अमरेशो महादेवो विश्वदेवः सुरार्यः अहिर्बध्न्यो निलाभश्च चेकितानो हविस्तथा अजैकपाच्च कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोद्धरः प्रभावः सर्वगोवायुर्र्यमा सविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्ण विभावी च सर्वकामगुणावः पद्मनाभो महागर्भश्चन्द्रवक्त्रो अनिलो अनलः बलवांश्च उपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सत्सत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुर्रलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थ छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः
भूतालयो भूतपतिर् अहोरात्रम् अनिन्दितः भूतालयो भूतपतिर् अहोरात्रम् अनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारकः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपः सक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावः तोरणस्तारणो वातः परिधिपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाण्ढश्च ध्रुवोऽथ हरिणोहरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समान्मायो समान्मायः तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नांगो महार्णव निपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोधिरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनोवधः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमालो महामालः शशि हरसुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिलोचनो विषन्नांगो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुख शरः सर्वायुधः सः निवेदनः सुखाजातः सुगन्धारो महाधनु गन्धपाली च भगवान् उत्थानः सर्वकर्मणाम् मंथानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंघननो महान् छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्रो शतजिव्यः सहस्रपात सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्ड विनिर्माता शतघ्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद् ब्रह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजः स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातरः मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकार महास्रग्वी नीलमौलिः पिनाकधृत् उमापतिरुमाकान्तो जाह्नवी भृगुमाधवः वरोवराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्त्र्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्ग सुसंक्षेपो विस्तर पर्ययो नरः ऋतु संवत्सरो मासः पक्षः संख्या समापनः कलाकाष्ठा लवामात्रा मुहूर्ताः क्षपाक्षणा विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सद्सद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिवेष्टिपम् निर्वाणं ह्यादनश्चैव ब्रह्मलोकः परागतिः देवासुर विनिर्माता देवासुरपरायणः देवासुर गुरुर्देवो देवासुर नमस्कृतः देवासुर महामात्रो देवासुर गणाश्रयः देवासुर गणाध्यक्षो देवासुर गणाग्रणी देवातिदेवो देवर्षिः देवासुर वरप्रदः देवासुरेश्वरो विश्वो देवासुर महेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसंभवः उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजो अमरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो ग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः श्रृंगी श्रृंगप्रियो बभ्रू राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव
नियमेन्द्रियवर्धनः सिद्धार्थसिद्धभूतार्थो अचिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् इति श्री महाभारतान्तर्गते श्री शिव सहस्रनामं सम्पूर्णम्।